परिपालयन्ता न्यायेन मार्गेण मयि मयि च गौरवणेभ्यो शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं श्रद्धां मेघाय स प्रज्ञं विद्यां पुष्टिं श्रमलं तेजआयुष्य आरोग्यं देहि मे अव्यवहानं ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षीयमामृतात्। गायत्री माता की जय। यज्ञनारायण भगवान की